श्री महागणाधिपतये नमः। दशमाध्यायं प्रारंभम। ఈ పదవ అధ్యాయంలో నాలుగు ఉవాచలు, ఒక అర్ధశ్లోకము, 27 శ్లోకాలతో కలిపి మొత్తం 32 శ్లోకాలు కలవు. ఓం ఉత్తప్త హేమరుచిరాం రవిచంద్రవన్నినేత్రాం धनुशरयुताकुशपाशूलम रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि द्रुतेन्दुलेखां। ओं नमश्चण्डिकायै। ओं ऋषिरुवाच निशुम्भन्निहतं दृष्ट्वा भ्रातरं प्राणसंमितम् हन्यमानं बलञ्चैव शुम्भक्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिणि। ॐ देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैतादुष्टमय्येव विशन्त्यो मद्विभूतजः ततः समस्तास्तादेव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका। ॐ देव्युवाच अहं विभूत्या बहुभिर्हरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठामि याजो स्थिरो भव। ॐ ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणाञ्च दारुणं शरवर्षैश्रितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्याण्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमदा दधे चिच्छेदि देवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमतु अभ्यधावत्ततां देवीं दैत्यानामधिपेश्वरः तस्यापततजेवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैशरैः तथापितोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातजामास हृदये दैत्यपुङ्गवः देव्यास्तञ्चापि सा देवी तलेनोरस्य ताडयतु तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धङ्घे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले
सक्षिप्तो धरणीं प्राप्य पुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्वाशूलेन वक्षसि सगतासुः प्रपातोर्व्यां देवी शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगस्त्वास्थ्यमतीवापनिर्मलं चाभवन्नभः उत्पातमेघासोल्काये प्रागाशंस्ते समययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तथैवान्येन ऋतुश्चाप्सरोगणाः वपुः पुण्यास्तथा वाता सुप्रभो भूद्दिवाकरः जज्वलुश्चाग्नजः शान्ताः शान्तादिग्जनितस्वनाः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः जगदम्बार्पणमस्तु।